ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಇವತ್ತು ಚೈತ್ರ ಮಾಸದ ಮೊದಲನೇ ಶುಕ್ರವಾರ ಈ ದಿನ ನಾವು ಒಂದು ಅದ್ಭುತ ಹಾಗೂ ಅಪರೂಪಕ್ಕೆ ಸಿಗುವಂತಹ ಲಕ್ಷ್ಮಿತಾಯಿಯ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀಸ್ತುತಿ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಬರೆದವರು ಶ್ರೀಮದ್ ವೇದಾಂತ ದೇಶಿಕರು ಈ ಶುಕ್ರವಾರದ ಇನ್ನೊಂದು ವಿಶೇಷತೆ ಇವತ್ತು ಸೌಭಾಗ್ಯ ಹಾಗೂ ಶೋಭಾನಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಖಂಡ ಸೌಭಾಗ್ಯತ್ವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ದರಿದ್ರತೆ ದೂರವಾಗ್ತದೆ ಅಪಾರ ಧನ ಲಾಭ ಸಿಗ್ತದೆ ಜೀವನದ ತಾಪತ್ರಯಗಳು ದೂರವಾಗ್ತವೆ ವ್ಯಾಪಾರದಲ್ಲಿ ಏನಾದರೂ ಅಡೆತಡೆ ಬರ್ತಿದ್ರೆ ಅದು ದೂರವಾಗ್ತದೆ ಮತ್ತು ಈ ಮಂತ್ರ ತಂದೆ ತಾಯಿಯ ರೀತಿ ಕಾಪಾಡ್ತದೆ ಜೊತೆಗೆ ಭಕ್ತರಲ್ಲಿ ದಯಾಭಾವವನ್ನು ಕೂಡ ಹೆಚ್ಚಿಸುತ್ತದೆ ನಿಮಗೆ ನಿಮ್ಮ ಸಮಸ್ಯೆಗಳಿಗೆ ಕಡಿಮೆ ಖರ್ಚಿನಲ್ಲಿ ಪರಿಹಾರ ಬೇಕಿದ್ರೆ ಡಿಸ್ಕ್ರಿಪ್ಷನ್ ಬಾಕ್ಸ್ ಹಾಗೂ ಕಮೆಂಟ್ ಬಾಕ್ಸಲ್ಲಿ ಕೊಟ್ಟಿರುವ ವಾಟ್ಸಪ್ ನಂಬರಿಗೆ ಮೆಸೇಜ್ ಮಾಡಿ ಕಾಲ್ ಮಾಡಲಿಕ್ಕೆ ಹೋಗಬೇಡಿ ನೀವು ನಿಮ್ಮ ಯಾವ ವಿವರವನ್ನು ಕಳಿಸ್ಬೇಕಂತ ಡಿಸ್ಕ್ರಿಪ್ಷನ್ ಬಾಕ್ಸ್ ಅಥವಾ ಕಮೆಂಟ್ ಬಾಕ್ಸಲ್ಲಿ ನೋಡಿಕೊಳ್ಳಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರು ಯಾವ ಅಸುರನನ್ನು ಸಂಹರಿಸಿದ್ದರು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಏ ತಾರಕಾಸುರ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಅರುಣ್ ಮಾದೇಗೌಡ ಅರುಣ್ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವಾ ಚೈತ್ರ ನವರಾತ್ರಿ ಎಂದು ಯಾರನ್ನು ಪೂಜಿಸಬೇಕು ಎ ಸರಸ್ವತಿ ತಾಯಿಯನ್ನು ಬಿ ಲಕ್ಷ್ಮಿತಾಯಿಯನ್ನು ಸಿ ದುರ್ಗಾ ತಾಯಿಯನ್ನು ಡಿ ಎಲ್ಲರನ್ನೂ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಉಗ್ರ ಹೆಸರನ್ನು ನಾಳಿನ ವೀಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀಸ್ತುತಿ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನೆಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಮಾತಾ ತ್ವಮಸಿ ಭಗವಾನ್ ವಾಸುದೇವ ಪಿತಾಮೇ ಪಿತಾ ಜಾತಃ ಸೋಹಂ ಜನನಿ ರೇಕಲಕ್ಷ್ಯಂ ದಯ माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयो रेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाय मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाय मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाय माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं माता मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाय माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेव त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाय माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः मातादेवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननीयुवयोरेकलक्ष्यं दयाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयायाः माता देवि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननियुवयोरेकलक्ष्यं दयाः माता देवित्वमसि त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोरेकलक्ष्यं